पटिगणनातु उत्तमं द्वितीयम्पि तृतीयम्पि धम्मथाय पुण्यथाय अतिकस्य अनागतस्य भिक्षुसङ्घस्य बुद्धप्रमुखस्य देमं पूजेमं पूजेमि इदं निदानं इदं मे पुण्यं सपासवकया भवन्तु निपानस्य पच्चेहोतु द्वितीयम्पि तृतीयम्पि इदं निदानं इदं मे पुण्यं सपासवकया भवन्तु निपानस्य पच्चेहोतु पटिसंख्यायोनिसो पिण्डपातं पटिसेवामि न गवाय न मदनाय न मुदनाय न पिसिनाय यावदेव युमस्याय सति क्रियापणाय विसुप्रीत्या स ब्रह्मचारुण्याय इति पुराणस्य वेदनं पठ्यङ्गामि न वज्रवेदनं यात्रा च मे भविष्याति अनवद्यता च भासुयारोत्साहाति साधु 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 बुद्धं